श्री गणेश प्रातः स्मरणम् उत्तिष्ठोत्तिष्ठ हेरम्ब उत्तिष्ठ ब्रह्मणस्पति सर्वदा सर्वतः सर्व विघ्नान् मां पाहि विघ्नप। आयुरारोग्यम् ऐश्वर्यं मां प्रदाय स्वभक्तिमतम् श्वेक्षणा शक्तिराद्याते दक्षिणा पातु मां सदा। प्रातः स्मरामि गणनाथम् अनाथ बन्धुम् सिन्दूरपूर परिशोभित गण्ड जुग्मम् उद्दण्ड विघ्न परिखण्डन चण्ड दण्डम् आखण्डलादि सुरनायक वृन्द वन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलम् च वरम् ददानम् तं तुन्दिलं धीरसनाधिपयज्ञसूत्रम् पुत्रं विलास चतुरं शिवयुः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तशोक दावानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकानन विनाशन हव्यवाह साहवर्धनमहं श्रुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातर्वृत्थाय सततं जः पठेत् प्रयतः पुमान् कराग्रे सत्प्रभा बुद्धिः कमलाकरमध्यगाम् करमूले मयूरेशः प्रभाते करदर्शनम्। ज्ञानरूपवराहस्य पत्नी कर्मस्वरूपिणी सर्वाधारे धरे नौमि पादस्पर्शं क्षमस्व मे। तार श्री नर्मदा दुर्वा समी मन्दार मोदित बिरदास्य मयूरेश दुःस्वप्न हर पाहि माम्। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा। गणनाथ सरस्वती रविशुक्र बृहस्पती पञ्चेतानि स्मरन् नित्यम् वेदवाणी प्रवृत्तये। विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरान् सरस्वतीं प्रणोम्यादौ सर्वकार्यार्थ सिद्धये। अभीप्सितार्थ सिद्ध्यर्थं पूजितो जः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। अगजान पद्मार्कं गजानन महामहिर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। अगजान पद्मार्कं गजानन महीर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। अगजान पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। नमस्तस्मै गणेशाय जत्कण्डः पुष्कराय ते यदा भोगधनध्वान्तो नीलकण्ठस्य ताण्डवीम्। कार्यं मे सिद्धिमायातु प्रसन्ने त्वयि धातरीम्। विघ्नानि नाशमायान्तु सर्वाणि शुरनायक। नमस्ते विघ्नसंहर्त्रे नमस्ते ईप्सितप्रदम् नमस्ते देवदेवेश नमस्ते गणनायक। इति श्री गणेश प्रातः स्मरणम् आम् श्री गणेशाय नमः। नारदो वाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं
भक्तावासं स्वरनित्यमायु कामार्थ सिद्धये प्रथमं भक्ततुंडं च एकदंतं द्वितीयकं तृतीयं कृष्णपिंगाख्यं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमीव च सप्तमं विघ्नरादीन्द्रं धूम्रवर्णं तथास्तमं नवमं भालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशन्ध्यं जपतिन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरप्रभुम् विद्यार्थि लभते विद्यां धनार्थिं लभते धनम् पुत्रार्थि लभते पुत्रान् मोक्षार्थि लभते गतिम् जपेत् गणपति स्तोत्रम् षड्भिर्मासे हि फलम् लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा जप समर्पयेत् तस्य विद्या भवित् सर्वा गणेशस्य प्रसादतः सिन्दूरकुङ्कुमहुतासन विद्रुमार्क रक्ताब्जदाडिम निभाय चतुर्भुजाय हेरम्ब भैरव गणेश्वर नायकाय सर्वार्थ सिद्धि फलदाय गणेश्वराय चिदचित पद गंभीरम गमागम पदोज्झितम गहनाकाश संकासम वंदे देवं गणेश्वरम श्री सनत कुमार उवाच शंकराद् ब्रह्मणा प्राप्तं पद्मयो निर्मया प्रभुः तदहं कीर्तयिष्यामि स्तोत्रं परम दुर्लभम् षष्ठ्यां चतुर्थ्यां अष्टम्यां चतुर्दश्यां विशेषतः पूजयेच्च गणाध्यक्षं श्रद्धा भक्ति समन्वितः अघैः पुष्पैस्तथा धूपैर्दीपैर्माल्यैश्च चामरैः वस्त्रैर्कुण्डलकेयूरैर्मौळिभिश्च वितानकैः भक्ष्यैर्भोज्यैरपूपैश्च मच्छैर्मांसैश्च मोदकैः पानकैः फलमूलैश्च होमैर्मन्त्रादिभिस्तथा गंगा हृदे तु गांगेयम् श्रीशैले तु गणेश्वरम् वाराणस्यां गजवक्त्रम् गयायां टंकधारिणम् प्रयागे तु गणाध्यक्षम् केदारे विकटाननम् लंबोदरम् कुरुक्षेत्रे नैमिषे च मदुत्कटम् जम्बुकम् दण्डकारण्यम् लोकेशं हिमवत् गिरौ विश्वक्षेनं तु विन्ध्याद्रौ मलये हेमकुम्भकम् नायकं पुष्करद्वीपे विघ्नेशं सल्मलिस्थितम् ईळावृत्ते विश्वरूपं हरिवर्षे घटोदरं त्रिनेत्रं सिंहलद्वीपे श्वेतद्वीपे तु वामनम् उज्जयिन्यां च लम्बोष्टं मालवे शूर्पकर्णकम् सौराष्ट्रे वरदं देवं कश्मीरे भीमरूपिणं सिन्धुसागरयोर्मध्ये स्थितं वै मन्त्रनायकम् हर्यक्षं यक्षभवनिं हरियक्षाभिधं विभुं पद्माभरणनामानम् कैलासे परमेश्वरम् महायोगं महेन्द्रे च शैहे वाराहरूपिणम् महोदरं च लुम्पायां चम्पायां शिखिवाहनम् पाशहस्तं चित्रकूटे च पूजये सर्वसिद्धिदम् बलमग्निगुहायां च पाटले सिंहवाहनम् पौण्ड्रे रौद्रमुखं चापि कलापि ग्रामके जयम् मेरुपृष्ठे कामरूपम् नन्दनं नन्दनीवनिम् विजयं वै गन्धवनिम् देवदारुवने गणम् आर्तानां विघ्नहरणम्
गंगा सागर संगमी महापथे विरूपाक्षम चित्रकूटे मदोत्कटम दुर्जयम जमुना तीरे स्तंभनम गंधमाधनिम भद्रवटे चांबरीशम मोहनम हस्तिनापुरी किष्किंधाया मुग्रकेतुम लंकायांतु विभीषणम कलिंगे वरुणं चैव गांधारे च मदोत्कटम अस्वस्थं च तरुष्केषु चीने शत्रुजयावहम् वज्रहस्तं कोशलेषु दाक्षिणात्येषु लोहितं शूलधृतकरं चैव मध्यदेशे प्रकीर्तितम् एकदंष्ट्रं पश्चिमाद्धौ पूर्वदेशे पराजितम् उत्तरे चारुवक्त्रं च वरिष्ठं त्रिपुरेषु च सुवर्णगर्भं विघ्नेशं नदीनां संगमे स्थितं गिरिसन्धेषु विज्ञेयं हिरण्यकवचाभिधम् सुमुखं नागरन्ध्रेषु नर्मदायां षड्भुजं महापुरे महामायां भद्रकर्णे हृदि शिवम् गोकर्णे गजकर्णं तु कान्यकुब्जे वराननम् पद्मासनं कामरूपे श्रीमुखं सर्वतस्थितम् वेदवेदाङ्गशास्त्रेषु पूजयेद् ब्रह्मणस्पतिं अष्टाषष्ठीषु नामानि स्तुतान्यद्भुतकर्मणः नित्यं प्रभातकाले तु चिन्तयेद् गणनायकम् एतत्स्तोत्रं पवित्रं च माङ्गल्यं पापनाशनम् शस्त्रखार्कोदवेताल यक्षरक्षो भयापहम् चोरारण्य भयव्याघ्र व्याधि दुर्भिक्षनाशनम् कृत्यादि माया समनम् सर्वशत्रु विमर्दनम् त्रिकालं जः पठेत् भक्त्या स भवेत् सर्वसिद्धिभाकम् गणेश्वर प्रसादीनं लभते शांकरं पदम् इति श्री आदित्यपुराणे गणेशस्तोत्रं सम्पूर्णम्।